येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि अ इ उन ऋलृक् ए ओङ् ऐ औच हयवरट् लण् ञमङणनं जभञ् घडधश् जबगडदश् ख फ छ ठ त चटतौ कपै शशसर् हल् इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः। चतुर्थोऽध्यायः। चतुर्थः पादः। प्राग्वः तेष्ठक्। वैष्णवी कृपया वदतु। प्राग्वः तेष्ठक्। प्राग्वः तेष्ठक् प्राग्वः तेष्ठक् तेन दीव्यति खनति जयति जितम्। तेन दीव्यति खनति जयति जितम् तेन दीव्यति खनति जयति जितम् संस्कृतम् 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 कुलत्थकोपधादन् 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 तरति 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 गोपुच्छाठै गोपुच्छाठं गोपुच्छाठं नौद्यचष्ठन् नौद्व्यचष्ठन् नौद्व्यचष्ठन् चरति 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 आकर्षात् ष्ठल् आकर्षात् ष्ठल् आकर्षात् ष्ठल् पर्पादिभ्यष्ठन् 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 श्वगणाठै च श्वगणाठं च श्वगणाठं च वेतनादिभ्यो जीवति वेतनादिभ्यो जीवति वेतनादिभ्यो जीवति वस्नक्रयविक्रयाठन् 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 आयुधाच्छ च आयुधाच्छ च आयुधाच्छ च हरत्युत्सङ्गादिभ्यः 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 भस्त्रादिभ्यष्ठन् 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 विभाषाविवधवीवधात् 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 अण्कुटिलिकायाः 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 निर्वृत्तेक्षद्यूतादिभ्यः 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 त्रैर्मं नित्यम् क्त्रेर्मं नित्यं क्त्रेर्मं नित्यम् अपमित्ययाचिताभ्यां कक्कनौ अपमित्ययाचिताभ्यां कक्कनौ अपमित्ययाचिताभ्यां कक्कनौ संसृष्टे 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 चूर्णादिनिः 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 लवणाल्लुक् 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 मुद्गादन् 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 व्यञ्जनैरुपसिक्ते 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 ओजःसहोऽम्भसा वर्तते ओजःसहोऽम्भसा वर्तते ओजःसहोऽम्भसा वर्तते तत्प्रत्यनुपूर्वमीपलोमकूलम् तत्प्रत्यनुपूर्वमीपलोमकूलं तत्प्रत्यनुपूर्वमीपलोमकूलं परिमुखं च परिमुखं च परिमुखं च प्रयच्छति प्रयच्छति गर्ह्यम् प्रयच्छति गर्ह्यं प्रयच्छति गर्ह्यं कुसीददशैकादशात् ष्ठञ्ष्ठचौ कुसीददशैकादशात् ष्ठञ्ष्ठचौ कुसीददशैकादशात् ष्ठञ्ष्ठचौ
उञ्छति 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 रक्षति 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 शब्ददर्दुरं करोति शब्ददर्दुरं करोति शब्ददर्दुरं करोति पक्षिमत्स्यमृगान् हन्ति पक्षिमत्स्यमृगान् हन्ति पक्षिमत्स्यमृगान् हन्ति परिपन्थं च तिष्ठति परिपन्थं च तिष्ठति परिपन्थं च तिष्ठति माथोत्तरपदपदव्यनुपदन् धावति माथोत्तरपदपदव्यनुपदन् धावति माथोत्तरपदपदव्यनुपदन् धावति आक्रन्दाढ्यै च आक्रन्दाढ्यं च आक्रन्दाढ्यं च पदोत्तरपदं गृह्णाति पदोत्तरपदं गृह्णाति पदोत्तरपदं गृह्णाति प्रतिकण्ठार्थललामं च प्रतिकण्ठार्थललामं च प्रतिकण्ठार्थललामं च धर्मं चरति धर्मं चरति धर्मं चरति उत्तमं धन्यवादः 31 वरुणादित्य 3181 to 300 okay हाँ विहान प्रगुण महोदय राम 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 सर प्रारंभं करोमि क्रयादिभ्यश्न स्तम्भुस्कन्भुस्कुल्भ्यश्नुश्च हलश्चानर्थौ छन्दसिशायदपि यत्ययो बहुलं लिङ्ग्याशिष्यं कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्म तस्यैव न दुहस्नु नमाम्यक्षिणौ कुशिरजो प्राजांह्यन् परस्मै पदं च धातोः तत्रोपपदं सप्तमी स्थम् कृदतिं वासरूपो स्त्रियां कृत्याः तव्यत्तव्यानि यरः अचोयत् चोरदुपधात् यति सहोश्च गदचर यमश्चानुपसर्गे धन्यवादः धन्यवादः हाँ ओके वेद पाठशाला स्टूडेंट्स फर्स्ट यार परांकुशवा फर्स्ट आमा सर अनिरुद्धन अनिरुद्धना फर्स्ट ओके अनिरुद्धन சொல்லுப்பா ஒற்றத்தரா சொல்லுங்க சரி प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ गुप्तिज्गिभ्यः सन् मान्बधदांशान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायां वा सुप आत्मनः क्यचे काम्यच्च उपमानादाचारे कर्तृः क्यंसलोपश्च वृषादिभ्यो भुव्यच्वेर्लोपश्च हलः लोहितादिडाद्भ्यः क्यशे कष्टाय कर्मणे कर्मणो रोमन्थतपोभ्यां वर्तिचरोः भाष्पोष्मभ्यामुद्वमने शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे
सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रङ्गह्य च पुच्छभाण्डतीर्थान्निं அடுத்தது யார் சொல்றா? அடுத்து நம்பி. நம்பி சொல்லு. प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ गुप्तिद्गिभ्यः सन् मान्बधदांशान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायां वा सुपहात्मनः क्यच काम्यच्च उपमानादाचारे कर्तुः क्यं सलोपश्च वृषादिभ्यो भुव्यच्वेर्लोपश्च हलः लोहितादिडाज्भ्यः क्यश कष्टाय क्रमणे कर्मणो रोमन्थथपोभ्यां वर्तिचरोः बाष्पोष्मभ्यामुद्वमने शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रङ्गः क्यच पुच्छभाण्डचीवराण्निङ् उत्तमम्. ராகவசுந்தரா இருக்காரா அவர் கிளாஸ்ல? உடம்பு சரியில்லை சுவாமி, இன்னைக்கு ஒரு நாள் கிளாஸ் வரலாம். வரலையாமா கிளாஸ்? ஓகே. ரெண்டு பேர் உடம்பு சரியில்லை. நீங்க ரெண்டு பேர் தானா அப்ப? ஆமா. अस्तु, धन्यवादः. तर्हि अग्रे कः वदति? रूपसुधा भगिनी. நீங்க ஆல்ரெடி நீங்க ஆல்ரெடி 40 சூத்திரம் ஏதோ சொல்லிட்டே இல்லையா? சொல்லிட்டு இப்ப நீங்க நேத்துக்கு ஒரு 100 சொல்லலாமா? 100 இல்ல, 20 தான் சொல்லுங்க. நான் எத்தனை சொல்லிருக்கேன் இப்ப? சரிங்க சார். இதுல இருந்து கிராதிப்யஷ்னால இருந்து சொல்லணும். அங்கே சொல்லுங்க. கிராதிப்ய 80 to 100. 80 to 100. without seeing. क्रादिभ्यश्च कम्भुस्कुम्भुस्कम्भुस्कुम्भुस्कुभ्यश्च हलश्नशानजौ छन्दसि शायजपि व्यत्ययो बहुलं लिन्याशिष्यं कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्मकस्यैव नदुघस्नु नमां यक्षिणौ कुशिरजोः प्राचां षन् परस्मैपदञ्च धातोः तत्रोपपदं सप्तमीस्थं कृदतिं वासरूपो स्त्रियां कृत्याः तव्यतव्यानीयरः अचो यत् पौरदुपधात् शकिसहोश्च गदमदचरयमश्चानुपसर्गे. धन्यवादः. आयते 100 आयते. गदमदचरण अपद्यपन्यवर्यागर्य पठितव्या निरोधेषु ಅದು ವರೆಗೆ சொல்லு. अस्तु, धन्यवादः. 100 ವರೆಗೆ சொல்லு. इदानीं धन्यवादः. धन्यवादः. इदानीं रामकृष्णन् महोदय. रामकृष्णन् महोदय. नमस्ते महोदय, श्रूयते वा? श्रूयते. श्रूयते. From memory I am telling yes. First time first 20 sir. Okay, please tell. Om Shri Gurubhyo Namaः. प्रत्ययः परश्च आदिदातश्च अनुदातौ सुप्पितौ गुप्जित्किद्भ्यः सन् मान वददान् चान्द्यो दीर्घश्चाभ्यासस्य दादौ कर्मण समानकर्तृकादिश्चायां वा सुपात्मनः क्यश
काम्यस्य उपमानादाचारे कर्तृक्यं सलोभश्च वृषादिभ्यो भुव्यश्च लोपश्च कलह लोहितादिडाज्य कष्टाय कर्मणे कर्मणो रोमन्त तपोभ्यां वर्तिचरोः वाष्पोष्मभ्य मुद्ममने शब्दवैर कलहाब्र कन्वमेघेभ्य करणे सुखादिभ्य कर्तृक वेदनाभ्यां नमो वरिवच्चित्रङ्गस्य पुच्छभाण्ड चीवराण्यं मुण्ड मिश्र लक्ष्ण लवण व्रत वस्त्र हलकल कृततुस्तेभ्यो णिच. उत्तमं, वेरी गुड. ओके, सौरभ महोदय. सौरभ जी. Saurabh ji, are you able to hear me? और निमिषं अवद्यपन्यवैपनितव्यानिरोधेषु. एक निमिषं. रूपसुधा भगिनी நீங்க மியூட் பண்ணீங்க ஒரு நிமிஷம். Who else have raised their hand? I just want to see. Saurabh, issue 7 minutes. Varun, Aditya, you have already chanted 20 sutras. So Meenakshi also has chanted. Meenakshi Vaikalathur, without seeing, if you want to chant, you can chant. Meenakshi Vaikalathur, you want to chant without seeing? Yeah, I will chant this or second pada. Which one? No, this one. 3-1. Everybody has to chant Tritiya pada only. Okay, yeah, 3-1. I will chant from here. Dato rekacho halade kriya samvihareyam. Please, I will watch screen. Dato rekacho halade kriya samvihareyam nityam kautilye gato lupasada chara japa bhada lupasada chara japa jabadaha dasha gribhyo bhavagarkhayam. I need screen please. न दृश्यते screen. You have to. क्षम्यतां. सत्यापपासरूपवीणातूलश्लोकसेनालोमत्वच वर्मवर्णचूर्णचुरादिभ्यो णिच हेतुमति च कण्वादिभ्यो यक्. Screen. I need screen. कण्वादिभ्यो यक् गुपूधूपविच्छिपणिपणिभ्य आयः ऋते रियं कमेर्लिं आयादयार्धधातुके वा. I need screen. सनाद्यन्ताधातवः शताशीलृलुटोः सिब्बहुलं लेटि कास्य प्रत्ययादाममन्त्रे लिटि इजादेश्च गुरुमतो नृच्छः दयायासश्च उषविदजागृभ्योऽन्यतरस्यां भीह्रीबृह्वां श्लुवश्च कृञ्चानुप्रयुज्यते लिटि विदाङ्कुर्वत्वित्यन्यतरस्याम् Thank you. Dhanyavadah. We will stop the class here today. Important announcement: tomorrow, on account of Vaikunta Ekadashi, there will be no class. We have some Parayanam in Vyoma Labs. We have this Gita chanting class from Gita chanting Parayanam from 3 to 6. I hope some of you must have received that mail on Gita chanting. If you can, India time 3 to 6. You can just, if you have not received the mail, no worries. You just 3 p.m. Madhyana, that is afternoon India time. You just come into the YouTube channel of Vyoma Labs.
Vyoma Samskrita Pathashala YouTube channel, you will be able to participate in the Parayanam. We will be doing full Gita Parayanam from 3 o'clock to 6 o'clock. So we will not be having the class, Ashtadhyayi class tomorrow on account of Vaikunta Ekadashi. There are other people who will be doing some observing fasting, and they'll be going to temple. All these things will be happening. People who are in Tirupati are very fortunate. Vaishnavi, Sumati, Kalyani and all, they are all very fortunate. They can go and visit Tirumala Bhagavan or Kalyana Venkateshwara, which is near their house. So we are not as fortunate as they are, but we will definitely, they will pray for us also. So tomorrow, on account of Vaikunta Ekadashi, not on account of Christmas, there is a holiday to our class. So don't think holiday to our class on account of Christmas. You should not tell. You should tell it is account of Vaikunta Ekadashi holiday is being observed. So dhanyavadaha sarve Vaikunta Ekadashi sarvesham Vaikunta Ekadashi parvanaha subhashayaha. Sarve Vaikunta Ekadashi मध्ये किं कर्तुं शक्यते? विष्णु सहस्रनाम पारायणं कर्तुं शक्यते, गीता पारायणं तु अवश्यं कर्तुं शक्यते. यदि शक्यते चेत् सुन्दरकाण्ड पारायणं. If somebody is interested and you want to join, we are having a Sundarakanda Parayanam at our house in the morning 6 to 11 a.m. If you want to participate in that, Google Meet is there. So please write to me or send me a message. If you know my number, I will definitely give you the link. You can join for the class. Maybe I should give the link here, but I don't know I have the link or not. You send me a message, I will definitely send that thing. But even otherwise, if you do not, you can. It's not a must that you have to do Parayanam with us or anything. You have to observe whatever you are observing from Sampradaya, whatever your elders are doing. Please do that continuously. And definitely Ekadashi, there are a lot of niyamas being told. I am not following most of the niyamas, so I will not tell any of the niyamas. But these Parayanams, etc., you can always participate. Gita Parayanam. Tomorrow is Gita Jayanti. Another thing which I forgot is tomorrow is Gita Jayanti also. So that is why we are doing Gita Jayanti Gita Parayanam. People who are free can join. 3 to 5 YouTube channel of Vyoma. If you have not got the mail, the mail is been sent, but it doesn't reach some people. There are some issues. Something will happen. Some of them will get the mail in a delayed manner. I don't know what is the issue. But still, YouTube channel. That is why YouTube channel is very easy to access. Just go to the YouTube channel. 3 o'clock we start. By 5 o'clock it will be over. 5:30 it will be over. Even if we do it slowly, 2.5 hours it will take. That's all. Entire Gita 700 shlokas. But it will be a very nice experience because it is being led by Brinda, who is studied Bhagavad Gita and implemented Bhagavad Gita in her life to some extent. She is a disciple of Jagadguru of Sringeri, and she's also studied a lot of Sanskrit, and she's very devoted. People who are attending her class, there are some students who are attending her class. They know about Brinda Karnam, I think. She will be leading the Parayanam. Okay. धन्यवादाः सर्वेभ्यः नमस्काराः. नमस्कारः. धन्यवादः. नमस्कारः. धन्यवादाः महोदय. महोदय एका शङ्का अस्ति. एका शङ्का अस्ति महोदय.